ॐ श्रीगणेशाय नमः। ॐ मङ्गलं भगवान् विष्णुर्मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनो हरिः। ॐ अपवित्रः अपवित्रो वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरः शुचिः। आचम्य ॐ केशवाय नमः स्वाहा। ॐ माधवाय नमः स्वाहा। ॐ नारायणाय नमः स्वाहा। ॐ ऋषिकेशाय नमः। गोविन्देति हस्तं प्रक्षाल्य प्रणवस्य परब्रह्म परमात्मा ऋषि देवी गायत्री छन्दा सर्वेशारम्भे प्राणायामे विनियोगः गुरुमन्त्रस्मरणं वा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः। हरिः ॐ पवित्रसौ वैष्णव्यौ सावितुर्वा रसव उत्पूनां पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपते पवित्रपूतश्चत्कामः पुने तच्चकेयम्। ॐ अपवित्रः अपवित्रो वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरः शुचिः। पुण्डरीकाक्षः पुनातु पुण्डरीकाक्षः पुनातु पुण्डरीकाक्षः पुनातु। ॐ पृथिवीति मन्त्रस्य मेरुपृष्ठ ऋषि सुतलं छन्दः कूर्मो देवता आसने पवित्रकरणे विनियोगः। ॐ पृथिव्या लोका देवी त्वं विष्णुना धृता त्वं च धारय मां देवी पवित्रं कुरु चासनं मां। ॐ नानस्तोकेतनये मान आयुखिमान गोकुमानो अस्वेकुरीरिकः मानो वीरानुद्रभामिनो वधीरः सदं त्वा हवामहे। ऊर्ध्वकेशी विरूपाक्षी मांसशोणितभोजने तिष्ठ देवी शिखामध्ये चामुण्डे च पराजिते। ॐ भोद्वीपदेवरूपस्त्वं कर्मसाक्षी यज्ञकृत् यावत् कर्म समाप्तिः स्यात् तावत् त्वं सुस्थिरो भव। ॐ चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वा प्राणसमुखाद्यग्निरजायत। दीपनाथाय नमो नमः।